वरुणस्य च नमो नैते गौरी धात्रे नमो ज्योत्स्ना चन्द्रूपिणे सुखेश कल्याणे प्रणतां हृदय कर्म नमो नैऋते भवतां लक्ष्मी श्रवणते नमो नमो दुर्गा दुर्गा भारत सर्व देव कृष्ण भूमि नमः आदि सोमा तिरोदर नंदा तस्मै नमो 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 जगदुजा देवी नते नमो नमो नमः या देवी सर्वभूतेषु विष्णु मादिशब्दा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेति विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्था नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्था नमस्तस्यै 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 नमो नमः इन्द्रियाणां जगलेषु या भूतेषु तत्त्वसि व्याप्तिदेवी नमो नमः चिद्रूपेण या कृत्स्नमेतद्व्यापिता जगत् नमस्तस्यै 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 नमो नमः सुरे पूर्वविष्णुया तथा सुरेन्द्रधने सेविता कर्तोषानुशुभेतुरीश्वरि शिवानि भद्राणि विहन्तु चापदा या साम्प्रतं ज्योतिते तथापि तैरस्माभिः या च सर्वभूतभक्तिविनम्रमूर्तिभिः ऋषिरूपा च एवं स्तवादियुक्तानां दीपान्वत्र पार्वती सुनाथभव्यायो यजानव्यर्पणना सा प्रवितां सुरां सुप्रभवद्विज्वितेतर्काशिष्कुष्णस्यासमद्भुप्रविच्छिवा स्तोत्रममेतद्क्रियते सुमते निराकृते सदेव समेते समरे निशुम्भेन पराजिते श्रीकृष्णादितस्य पर्वतं सुधाम्बिका कौशिकेति समस्तेषु लोकेषु गीयते तस्यां जगतां तु कृष्णावत्सावि पार्वती कारिकृतमाख्यात हिमाचलकृतास्य ततोऽम्बिकां परं ब्रुवं प्राणं सुमरोहं तदचण्डो मुण्डस्य वृद्धो शुम्भयोः दाम्यं शुम्भय चाख्यात देव सुमनोहराख्या प्रसिद्धिर्महाराज भासन्ति हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं जायतां काव्यसौ देवि क्रियतां चासुरेश्वरा श्रीरत्नमतिचार्वाङ्गी द्योतयन्ते दिशस्त्वषा दिशति दैत्येन्द्रतां भवन्तः यानि रत्नानि मनयोजाश्वादिनि वै प्रभोदलोके समस्तानि साम्प्रतं भान्ति ते गृहे रावतः समानीतो गजरत्नपुरेन्द्रात् पारिजातदुर्जायं दैवो जयश्रवाय विमानवत्सयुक्तमेतदिशदेवलिङ्गने रत्नभूत्मिहानितमिदासीवित्यसोऽद्भुतं दितिरिष्मापद्मसमानसुधनिशुरात् किञ्जल्कीनि ददौ चां जगन्ति वरुणं वेजवञ्चनास्ति तदायं जेन्द्रवरुणयस्य प्रजास्य प्रजापते उत्तरोदगां शक्तिर्द्वयार्था भ्रातया समस्तानि मेषा कल्याणे द्वया कस्मान् गृह्यते ऋषिर्वचन संवेदवच शुम्भ सतदक्षिणमुनि प्रेषयामास सुग्रीवदूतं देव्यमः सुरम् इति। त्रैलोक्याधिपति शुम्भो निशुम्भश्चापितादृशः किं त्वत्र तत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा। यो मां जयति संग्रामे यो मे दर्पं विरोधि यो मे प्रतिबलो योगे समे भरतः भविष्यति। तदा गच्छतु शुम्भोऽत्र निशुम्भो वा सुरा मां जित्वा किं दृढात्र पाणिं गृह्णातु मे लघु। दूत उवाच भवलिप्तासि महेवं तं देवी ब्रूहि माग्रद त्रैलोक्यकभुवां श्रेष्ठे दग्रे शुम्भ निशुम्भयोः निनामि दैत्यानां सर्वे देवानां वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः धृतुमेघिका इन्द्रान्त्या सकला देवा चतुर्येषां संयुगे शुम्भादिनं तेषां स्त्री प्रास्यमुखं सा त्वं गच्छ मयि भोक्ता पाशं शुम्भ शुम्भयोः केशगनिरोधगमिष्यसि। देव्योवाच इमे तद्बलि शुम्भो निशुम्भश्चाति वीर्यवान् किं करोमि पुरा सा त्वं गच्छ मयोक्तं सर्वमादृता तदा चक्षुषा सुरेन्द्राय सा च युक्तं करोत्। ॐ स्वस्ति श्री मार्कण्डेय पुराण सावर्ण्य किपुरं देवी महादेवी संवादनां पंचमोत्सव श्री दुर्गार्पणमस्तु। ॐ ध्यानम् नागाधीश्वरविश्चरां फणिपणो तं सोरुरत्नावली भास्वदेहलतां दिवाकरणिवां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रादचूडां परां सर्वज्ञेश्वरभैरवाख्य निलयां पद्मावतीं चिन्तये। ॐ ऋषिर्वाच इत्याक्रमचो देव्या स दूतोर्मर्षपूरिता समाचर समागम्य दैत्यराजा विस्तरात् तस्य तद्वाक्यमाकर्ण सुरार्थ सक्रोधा प्रादैत्यानमधिपं धूम्रलोचनं हे धूम्रलोचनाशे त्वं स्वस्य निपरिवारिता तामानये बलादुष्टां केशाकर्षणविबलां तत्परित्राणदा कचित् दीपधृते परा सा तव्यो परो भावि यक्षगन्धर्वे ऋषिरुवाच तेन ज्ञप्तः शीघ्रं स दैत्यो धूम्रलोचनः वृथा षष्ठासहस्राणामसुराणां वृतं ययौ सदृष्ट्वा तं ततो देवीदुना जलसंस्थितां चकादोच्चैः प्रयाहीति मूलं शुम्भयोः निश्चयेन चेत्प्रत्यात् भवति मद्भारं भविष्यति। ततो बलानयामेष विफलां देव्योवाच दैत्येश्वरेण प्रेतो बलवान् बलसंवृतः बलानयसि मामेव तथा किं ते करोम्यहं। ऋषिरुवाच युक्तिसभेदावत्तामसुरो धूम्रलोचनः हुङ्कर्णतें भस्मसा चकारां विगता अथ कृतं महासैनमसुरानन्दाम्बिका भवर्षजागतिचिन्ता शक्तिः परश्वतैः ततो तत्सदा कोपाद कृत्वा नादं सुभैरवं पपातासुरसेनायां सिन्नो देव्या स्ववाहन प्राणकृत्यानासेन चाभरण आक्रम्य च दरेणान्यान् जगा जगा महासुरान् केशन्वाड्यामसनके घोषानि केसरदातल प्राणशिरान् कृतवान् हृदय विचिन्नवाचर्चगतासेन्दापरे प्रभुचरुद्रं घोषाधन्येषां ददकेसरः छानिन्दबलं सर्वं जयं नीतं महात्मना तेन केसरिणा दिव्या वारणते गोपिना श्रुत्वा तमसुरं दिव्या नीतं धूम्रलोचनं बलं च चेतं कृष्णं देवी केसरिणा हे शुम्भ पुष्पदादरागाव्यामचतुर्मुण्डो महासुरौ चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्पत्वा यदेव सर्वैरसुरैर्विन्यतां तस्यां मदां दुष्टां सिंहे च विनिपाते दशकभागमदां पत्वा गृहीत्वा दामधामिकाम्। ॐ स्वस्ति श्री मार्कण्डेय देवी माहात्म्ये शुम्भ शुम्भ सेनानि धूम्रलोचनमोज्ज्वनां षष्ठोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् एयं रत्नपीठे शकुकलपटं शृण्वतीं श्यामलाङ्गीं नस्तैकाङ्घ्रीं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कालाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुपदां चित्रकोदभासिबालां। ॐ ऋषिरुवाच आज्ञप्ता सतो दैत्याचण्डमण्डपुरोगमा सुदृग्मूलोपेदायुरपितायुधा ददृशुष्टतो देवीं शतासां व्यवस्थितां सिंहसोपरि वैरेन्द्रसिंह मतिकान्तिरन्ते दृष्ट्वा तां समातुमतं चक्रुतथा आग्रजापदरा ददाने तत्समीपगाः तदा गोपांशकारोचैरम्बिका दानप्रति गोप्यजावदनं वशेवनभूतथा भृगुलिमृला तस्या बलालफलकादृतं करालीकरालवदनां निष्कन्तसि पाशने विचित्र खट्वाङ्गधरा नर्मलभूषणा द्विविचरं परिधाना शुभांशादि भैरवादि विस्तार वदना जीवारण भीषणा निमग्न रक्तनयना नादावृत्तिमुखा चाफी गणपताखाद्यन्ते महासुरान् सैन्य तत्र सुरारीणामभक्षयद् तद्बलं भाष्णिग्रहाङ्कुशयो ग्राहियोद प्राश्निग्रहाङ्कुशग्राहियोद घण्टा स्मृता समादैकहस्तेन मुखिषे वरुणान्तदेवतोदं दैवयोदं दुर्गैरथं सरदिनासरिशिवद्रे दशमे च व्यन्तति भैरवम् एकं चक्राह केशेषु देवायां जावरमादिनाकं विजयवान्यमूर्धानि सहस्राणि मात्राणि वदासुरै मुखेन चक्राह रुषासस्निमदानपिबलं तद्बलं सर्वसुराणां दुरात्मनां वर्धापजान्यनाजादारता आसिनानिता केचित् केचित् कटवागदाडिता जगमर्विनाशमसुरा दग्धाभिग्राभ्यता धणे तद्बलं सर्वसुराणां देवातं च स्वाचण्डविदुन्द्राव तां काल्यमतिभीषणं सर्वशिर्महाभीम भीमा चिन्तां महासुरसुरः छादयामास चक्रे च मुण्ड शब्दे सहस्रश तानि चक्राण्येकानि विषमानन्दनमुखं अपूर्यतारकबिम्बानि सुबहूनि घनोदरं ततो जासदृशा भीम भैरवनादिने कालिकरालवक्त्रान्तर्दूर्दर्शदस्नुन्दिला उत्थाय च महासिंहं देवि चणमधावतं कृत्वा चाशकेशेश्वरस्तेनासिनाचल अदमुण्डपधावद्दां दृष्ट्वा चण्डनिपातं तमाभिवाद्य तमसा खड्गाभ्यतमृषा हतशेषं तथा सौम्यम् स्वयं शुभं शुभं जानिष्यसि ऋषिर्वाच तवन्तौ ततो दृष्ट्वा कल्याणे ललितं चण्डिकावचस्माचण्डं च मुण्डं च गृहीत्वा तं भागता चामुण्डितो लोके ख्यातो देवीषितो ओम स्वस्ति मार्कण्डे प्राण सावर्णिक मन्त्र देवी मानवशं नमो नमो च नाम सद्मो स्वस्ति दुर्गार्पणमस्तु। करुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्तां अणिमादिभिरावृतां मयूखै रहमीं देव विभवये भवानीं। ओम ऋषिर्वाच चण्डे जनिति ते ते मुण्डजनिपते बहुलेषु सैन्येषु शैतेषु सुरेश्वर तथा गोप्राधीना चेता शुम्भः प्रतापवान् उद्योग्यं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वलैर्दैत्याः षडशीतिरुदाय कोटिवीर्याणि वैशतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालका दवृतामोजः कालकस्दासुरायुद्धा सज्जा निर्यान्ति अकया त्वरिता मम इत्याज्ञाप्य शम्भो भैरव शासनान्निर्जगामहासैन्यसहस्रैर्भुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तस्य निमति भीषणं जास्वनि पूरयामास धरणी गगनान्तरम्। तदा सिंहो महानादमदेव कृतवान् नृप निन्दनादमम्बिका। विष्णूनां रथेन्द्रशक्तयः शरीरे विभिन्नश्रम्यां तद्रूपचण्डिकायस्य देवस्य रूपमिदा भूषणवान् योद्धमाययौ संशक्तिमानाग्रे साक्षुर्मण्डलो यदा ब्राह्मणः यथा ब्राह्मणशक्तिर्ब्रह्माणि सा विधीयते। महेश्वरी वृषारूढा त्रिशूलवरधारिणी महायवल्या प्राप्ता चन्द्ररेखा विभूषणा कौमारीशक्तिहस्ता च मयूरवरवाहना युद्धभ्ययुद्धनम्बिका गुरूपिणी तथैव वैष्णवी शक्ति गरुडोपरि संस्थिता शङ्खचक्रदा शाङ्गखड्गहस्ता विभाजयौ यज्ञपरा मधुलं रूपं या बिभ्रतो हरेः शक्ति साभयो तत्र वाराहिं बिभ्रति तनुं स्नासिंहसिंहस्य वृद्धि सदृशं वभो प्राप्ता दृष्टाक्षेम क्षिप्रनक्षत्रसन्नतिः वज्रस्तावैवेन्द्रगजरोजो गजराजो परिस्ता प्राप्ता। सहस्रणेन यथाशक्तिदैव साधुरा देवशक्तिभिः अन्यन्तामासुरा शीघ्रममृता चण्डिकां ततो देवशरीरातु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्तुप्रा शिवा शत्रुनाथे सा चाधुमजटिलामीशानपराजिता दूतत्वं गच्छ भगवन् वाशं शुम्भयोः शुभ्रूशुम्भं निशुम्भं च दानवधिकरविधौ ये चानेशानवासत्रदास्वमसिदाः लभदां देवासन्दमिर्वजः द्वियं प्रयातपादलं ते जीवितं च तद्बलाबले पादचेद्बन्धो यदुगाञ्जना तदा गच्छत जीवापशतेन वाजितो नियुक्तो दौतेन तया देव्या शिवास्वं शिवदूती लोकेऽस्मिन् सा सा ख्यातिमागता ते शुद्धा ज्योतिषा सर्वा ख्यातमासुरामर्षा पूरिता जगमनिद्रखाद्यानि सा तदपदमेव आयुषशक्तिभिः भवत्शोर्ददामर्षास्तं देवीं षोडशक्तिप्रसदां चेदिल्यात्माद धनुर्मुक्तैर्महेशुभिः तस्याग्रता काले शूलपादविधारितान् खट्वाङ्गपदान् चारिन् कुर्वते विचरता कमण्डलो जलाक्षेपद्वीर्यानन्दोजसः ब्रह्मणि चक्रो शत्रुनेन स्मधावति महेश्वरि त्रिशूलेन यथा वैष्णवे दत्ताञ्चकार गोमणि यथा शक्तातिगोपना इन्द्रकुलिष्पातेन शतशोधितानवपीतुर्विदारिता धा पृथिव्यां रुधिरोगप्रवर्षणदण्डप्रहारविध्वस्ता धंसाग्रक्षेतवंशसपरमूर्धनपदं चक्रेण च विदारिताः नगदविदातान् भक्ष्यन्ते महासुरान् नारसिंहच राजौ नादापुणितकम्बला चण्डाटहासरिसुराः शिवदूते विदुष्टापेतु पृथिव्यामदाञ्चकादातसाददा वैद्यमदृढं क्रुद्धं मृदयन्तं महासुरं दृष्ट्वा विपाये विविधैर्षुर्दैवारि सानकाफलान् परां दृष्ट्वा दैत्यान् मातृगणादुतां योधुं वा योधुर्दुरतिबीजं महासुरातिबिन्दुरदा भूमपतति शरीरदा समुत्पतति मेदिनापतप्राणदासुरा वेदशेन्द्रपान्द्रशक्तमासुराः तथा चन्द्रसुवज्रणज्योतिबीजमदाटकुलेशानतस्यासुभद्रापशोणतमपतसु सदा योधासुरतुरुपादपराक्रमः यावन्तपदासरसरराधविन्दवदामन्तपुर शारदसम्भवः सममातृभिरत्युग्रशस्त्रपादादिभीषणं पुनश्च जाता सुदर्श वैष्णवी समरे जैनं चक्रणं जगानकुदादाडयामजने वैष्णव जगन्विन्नसदोधिरस्रावसमवैष्णवसुरशोजगद्व्यातन्त्रप्रमाणे महासुरैः शक्तजगानकौमारि भारजवत्सासिना माहेश्वरिशूलेन बीजं सर्वा वनदृदय मातृः कोपसमाविश्वरतिबीजं बहुधा शक्तिशूलादिभिर्भवपादियोभिरक्तौकस्तेन चन्द्रसुरा तैश्चासुर सकलं जगद्व्याप्तमासीत् ततो देव्या भयमाजगमृतमन्तरं जन्नं सुरान् चण्डिकाभ्राशतुरवाचकालं चामुण्डे विजनमदनं कुर्मचन्द्रपाद सम्बोधनवतिपदं मासुरान् रक्तबिन्दो प्रतिज्जत्वमतीर्णानेन वेगिना भजन्ति चरणे तदुत्पन्न मासुरान् देवमेषां जयत्याचरणतो गमजते भज्यमान द्वयाचोग्र न चोद्बन्ते चापरे तद्वादां ततो देवी शूलं जगानतं मुखेन कालिचक्रयरतविजशोणितं ततो चापजगानदगदयात्रं चण्डिकां न जासा वेदनां जगजगतपादलकमपि ससातस्य देहादुपस्रावशोणितं यतस्ततः चामुण्डा समृद्धि जते मुखे समृद्धा येसा रक्तपादर्मासुरा जांजगादा चामुण्डा भवोदशोणितं देवी शून्य वज्रबाणे रसे वृष्टिभिः जगन्नद्विजं चामुण्डाभितिशोणितं सभवातमहि वृक्षसंगमादानिरागज महीफलद्विजमासुरा मुदुलं वा तेषामातृगणो जातुर्नतसंगमतोम स्वस्ति श्रीमार्गणपुणा सावणिकमणि देवात्मे रक्तबीजमोक्षो नाम अष्टमोत्सवसरे दुर्गार्पणमस्तु। ध्यानं वन्दोगाजनिभमशिराजमालं भाषाङ्कुशौ च वर्धामनि बाहुदण्डि त्रिनेत्रं मर्दां विकेशमणिसमप्राश्रयामयं राजोवाच ॐ विचित्रमिदमाख्यातं भगवन् भवतामादिवचरितमात्मवर्तिविदपदाश्रितं भूयसि चाम्यं श्रोतुमृतिविजयनिपादिते। बलवृताः यन्तं जनिकां गोपादकृत्वा मातृविद्युतो युतमति वासीति व्याजमनिशम्मयोः शरवर्षमति भोगरमेघयोरिवर्षदोचिदादाराजाभ्यां चण्डिकासु सुरतकरेशयामासु चाङ्गेषु सहस्रोगैरसुरेश्वरौ निशम्भो निशितं घटकं चर्वचादा सब्रो नादाड्यन्मूर्तिसिंहं देव्यमानं मध्वं तडिदेवाने देवी चूर्णम्यास्य मध्वं चेत चर्मचापचन्द्रकं छिन्ने धर्म च छिन्ने चरमणे खड्गे शक्तिं शिवसुराधामभ्यस्य विदा चक्रे शरणकृणामेकमुखादकुपादमातु निशुम्भोदशूलं निग्रहादानवायातमूर्तिपादेन देवी चर्चापजूणे पापविद्यात्पदां सोऽपि जीवचण्डिकां प्रति सापि देवत्रिशूलेन भिन्नमसुतमागता तदर्पणश्वासं तमायातं तत्भङ्गमम् आहत देवी प्राणोग्रपाद्यत भूतलस्मिन् विद्ये भूमनिशुम्भे भीम विक्रमे भारतरतिविषकणं क्रुद्ध प्रयोहं तमम्बिकां सरथस्तदात्युच्चैर्गृहीतप्रमाणितैः भुजरिष्टाभिरतुलैर्व्याप्याशेषं भवौ नमः। तमायान्तं समालोक्य देवी संवाद्य शब्दं चापि धनुषकार देवदूतं पुर्यामासिक कुवनिजघण्टाधरणे च समस्ते सन्यन्त च विधायनाथ सिंहमानाथ त्याजिते महामदैः पूर्यामासिकनं गां तदैव दिशोदिशतकाल समुद्पदकरं शुभमदार्थे कराभ्यं धरणादन पाक्सुना चतुर्वितार शिव शिवचकार तै शब्दैर् तै शब्दैरसुरास्त्रेषु शुम्भगोपं परं देव तस्मात् दुरात्मस्तिष्ठतिष्ठति वाचारामि कायदा तदा जय देवी धमदेवैरकाशंसे सुमे नागत्या शक्तिर्मुक्ता ज्वाला ते भीषण आयान्ति वनिकूटावसा निरस्तामोल्का सुमेनादेन शुम्भस्य व्याप्तं लोकद्रानविघातनि स्वनो घोरचैति पारमणिपते शुम्भ मुक्ताञ्चरान् देवी शुम्भस्तात्प्रदेहि भूमप्रोषितो निपाततो शुम्भ सम्प्राप्य चेतनावादकारं जगान् देवीं कालीं श्रीराम तथा पुनश्च कृत्वा पुनमिदं दर्शयसुरसकरधन्त्रिशादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशे चेतानि चक्षणे सहस्रे सायकांश्च तान् वेगेन गदामादचण्डिकां पदविहन्तं दैत्यसिनास्मृतदशपददेवाशुगतां झञ्झेत् चण्डिका घटिकेन। उत्तप्त हेम रुचिरां रविचन्द्रवहनि निद्रां धनुषरितां कृपाशूलां धर्मे जुमजुमयोः पश्यतां सर्वदेवानां शरणां च धरुणां सर्वशितैर्धरुणहितयोर्वतमोद्भूय सर्वलोकभयङ्करं दिव्यानि शुद्धो मोचयानदां मेघाभञ्जतानि तद्यन्त तत्प्रतिघातकर्तृभिः भूतानि सहस्राणि दिव्यानि परमेश्वरभञ्जतैलीपगृहं तदशरसुधर्मि देवी तमायान्तं ततो देवी सर्वदेवजनेश्वरं सकतमद्यामसे शूलेन वचसि सकदासुपातर्यं देवी शूलाविचलचलं सकलां हृदयं सप्तदिवं समृतं सप्रसन्नमखिलं हति तस्मिन् दुरात्मनि जगत्शास्त्रमधिव निर्बलं च भवन्नवः तत्पादमेघाचलकाय प्रागसमं सरितबाहिर्वाहिन्य सदा सन्ततपादिते तव देवना सर्वे हर्ष निर्मनस भवन्यते तस्मिन् गन्धर्वलितं जगो अपाद्यं सदैवानेन दुःशाप सर्वगणाः भवो पुण्या सदा वादा सुप्रभो दिवाकर जजुलजाग्न शांता शांता जिज्ञासा स्वला ओम स्वस्ति मार्गक्रमण पुराण सामणि गुण शुभ मोक्षो नाम दशमोत्सवः श्री दुर्गार्पणमस्तु। ध्यानं बालरविद्युतिमिन्दु किरीटां तुङ्गकोचानयनात्राय युक्तां स्मेरमोघ्यं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशिम्। ओम ऋषिर्वाच दिव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरवनिपूर्वकमस्तां अध्यायनीं दोषोरुचिलवादिकाशि भद्रां च विकाशिदाशा देवी प्रपन्नति हरे प्रसीद प्रसीद मादर जगतो कैलस्य प्रसीद विश्वेश्वर पाहि विश्वां त्वमीश्वरि देवी चराचरस्य आधारभूता जगदस्त्वमेका महीस्वरूपेण यदस्थितासि अपां स्वरूपस्थित यद्वयैतदाप्यायते कृष्णमलङ्ग। वीर्य त्वं वैष्णवी शक्तिरानन्दवीर्य विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं मे प्रसन्ना भुवि मुक्तिहेतु विद्या समस्ता तव देवी वेदा श्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयेतत् कार्तेषु देशव्य परापरोति सर्वदा देवी सर्वमुक्तिप्रदायिनी। कलाकाशादिरूपेण परिणामदायिनि विश्वसुप्रतौ शक्ति नारायण नमस्ते सर्वमंगल मंगले शिवे सर्वार्थसाधिके शरणत्र्यम्बके गौरी नारायण नमस्ते सृष्टि स्थिति विनाशानां शक्तिभूते सनातने गुणाश्रय गुणमये नारायण नमस्ते शरणागतीनाथ परित्राण परायणे सर्वस्यार्थे देवी नारायण नमस्ते हंस युक्तिमान हसे ब्रह्माणि रूप धारणे घोषामचरके देवी नारायण नमस्ते शूलचंद्राय धरे महावृषवाहिनी माहेश्वरी स्वरूपेण नारायण नमस्ते मयूरकूटवृते महाशक्तिधरेण कौमारी संताने नारायण नमस्ते माशंक जगदा शांग गृहीत ब्रह्मणे प्रसीद वैष्णवी रूपे नारायण नमस्ते गृहीतोग्रमहाजग्रे सुन्दरे वराहरूपिणी शिवे नारायणी नमोस्तुते नृसिंहरूपेण हन्तुं दद्यान्कृतोत्तमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रणेनोज्ज्वले विद्यप्राणहरे चेन्द्रे नारायणी नमोस्तुते शिवदूती स्वरूपेण महदति महाबले घोरूपे महारावे नारायणी नमोस्तुते संसाकरालवदने त्रिशोमालाभूषणे शरणमुण्डमुण्डमुद्रे नारायणी नमोस्तुते लक्ष्मीलज्जे महावेदे षष्ठे पुष्टे श्रुते ध्रुवे महारात्रि महावेन्दे नारायणी नमस्ते वेदे सरस्वती वरे भूते पावृतामसे नियते त्वं प्रसीदेशे नारायणी नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयवस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। एतद्दे वदनं सौम्य लोचनत्रयभूषितं पातु न सर्वभीतिभ्यः नमोस्तुते ज्वाराकलालमद्युग्रमशेषासुरसूदनं शूलं पातु नो भेदर्भद्रकाली नमस्ते हिनस्थिते तेजांसि शूनेन भूया जगत् सा खण्डा पातु नो देवी पापेभ्यो नस्तानि वसुरासुरिवशा पङ्कजर्चितकरोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां न वयं रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताया श्रद्धां प्रयन्ति एतत् कृतं यन्गदनं त्वया धर्मं द्वेषां यविमासुराणां रूपैरनेकैर्बौधात्ममूर्तिं त्वाम्बिके प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च का त्वधन्या ममत्वगर्तेति महान्धकारे विभ्रामयते तदेव विश्वं रक्षांसि यत्तुग्रविशासे यत्र रयोदस्यु बलानि यन्त्र धावानलो यन्त्र तत्राम्बे मन्ये तत्र स्थितं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश वन्द्या भवति भवन्ति विश्वाश्रयाये त्वयि भक्ति नम्र देवी प्रसीद परिपालय नूरिभीतिर्नित्यां यदा सर्वदा तदुनैव सन्ध्या पापानि सर्वजगदां प्रथमं नयाशु उत्पादभागजनितांसि महोपसर्गां प्रणदानां प्रसीदत्वं देवी विश्वातिहरिणि त्रैलोक्यवासिनामीडे लोकानामर्दव देव्युवाच वरदां सुरगणा वैवरं यन् मनसि चित तं वृणुद्धां प्रेच्छामि जगदामुपकारकं देवौचुः सर्वपादा प्रशमनं त्रैलोक्यासेखिलेश्वरि एवमे कार्यमस्मद्वैर्विनाशनं देव्युवाच वैवसुतेन्द्रे प्राप्ते अष्टामश शुम्भो निशुम्भ चैव नावत्पत्स्येति मासृ नन्दगोपगृहे जाता यशोदा ततस्तो नाशयिष्यामि विन्ध्याचलनिवासिनि पुनरपि रौद्रेण रूपेण पृथिवीतले अवतीर्णयिष्यामि विरचितान् भक्षयन्ता च तानुग्रान् विप्रचितान् मासुरान् रक्तादन्ता भविष्यन्ति दाडिमे कुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवा स्तुवन्तो जारिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतकवार्षिक्यामनावृष्टामनम्मसि मुनिभिः सतता भूमौ भविष्यामि योनिजा तदा शतेन नेत्राणां। पश्यामि यन्मुनीन् कृतिशन्ति मनुजा सदाक्षीमिति मानदा ततो अमखिलं लोकमात्मदेह समुन्वयैः भरिष्यामि सुरासागैरावेशे प्रणधारकैः शाकं मृदिविख्यातिं तथा यास्यामि अम्बे तत्रैव च वदिष्यामि दुर्गमाख्यमासुरम्। प्रज्जामिदाभीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षेषां निनां द्राणकारणा तथा मामुनियं सर्वे स्तोषन्त्यानमूर्तयः भीमादेवीति विख्यातम्। शमीमासुरम् अमृतिजमां लोका सदा शोषन्ति सर्वदा तिथं यदा बाधादानभवता भविष्यति तदा तदावतीर्यां करिष्यामि संजयम्। ओम स्वस्ति श्री मार्कण्डेय पुराण सावर्णिक मन्वन्तर देवी महात्म्य दिव्य स्तुति नैमय एकादशोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् ॐ विद्युदाम समप्रभा मृगपदे स्कन्दस्थितां भीषणां कन्यामे गरवालकेटविलसत् हस्ताभिरासेवितां हस्तैश्चाग्रगदासिकेटविशिखां चापं गुणं तर्जनीं विभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देवी वाच विस्तवै च मां नित्यं स्तोषते समाहिता तस्यां सकलां बाधां नाशिषां शंसं मधुकैटं नाशं च महिषासुरघातनं कीर्तिषन्ति ये तद्वद्वदं शुभ्रमयोष्टम्यं चतुर्दश्यां नव्यं चैकचेतसा श्रोष्यन्ति चैव ये भक्तं मम वात्ममुतं नातिशं किञ्चित् दुर्गतो न चापदः भविष्यन्ति न दारिदं चैव राजदान शस्त्रान् रतो योगात् समर्चति तस्मान् मैदानमाहतुं समाहितैः सदा भक्त्या परं सुस्तनमिद उपसर्गान् शेषान्तो महामारी समोद्भवान् तत्रादिमिदमुत्पादं मां शमयेन्मम पठते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि नाजानितं तत्र मे सदामबलिप्रदाने पूजायामग्निं कार्ये च महोत्सवे सर्वमेतच्चरितमुच्चारं श्राम्येव जानदा जानदा भावि बलिपूजां तथा कृतं प्रतिष्ठामि अमृतवनि होमं तथा कृतं शरत्काले महापूजा क्रियते अजपशकि सस्यामि धर्माहतं श्रुतादि संहिता सर्ववदामि धन्दां सदान्वितं मनुष्यमुपसादेन। ऋषिरुवाच इत्युक्तः भगवती चण्डिका विक्रमशमदामे देवानां देवी देवानाथं स्वातिगन्धापुरा यज्ञभागवजा सर्वे च कृविनिधार्या तथा च देवयानि ते शुम्भे देवरूपो युधि जगद्विदंसने तस्मिन् महोग्रदुलविक्रमे शुम्भे च महावीरे शेषपादालमायो एवमुक्ति देवी सा नित्या पुनः पुनः सम्भूय गुरुदे भूप जगत परिपालनम् तैः तन्मूयते विश्वं सै विश्वं प्रसूयते सा च विज्ञानम् तुष्टारिद्धिं प्रयच्छति व्याप्तं सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्य महाकाल्य महामारी स्वरूप सेवकाल्य महामारी सेव श्रीभूतजा श्रीं करोति भूतनं सेवकाल्य स्नाते भवकाले सेव लक्ष्मीवृद्धि प्रदागृहे सेवावे तदा लक्ष्मीनाशाय जयते सुधा समुजिता पुष्पे धूपगन्धादिभिस्ता तदा देवी तं बुद्धां च मतिं धर्मगतिषां ओं स्वस्ति मार्कण्डेय पुराण सावर्णिक वनन्द्र देवी महात्म्ये फलसुधिनां ददातु श्री दुर्गार्पणमस्तु। ध्यानम् राजं शतशत्रुबलं बलात् सोऽपि वैशसतो ज्ञानमवृणिर्मानसं मिति प्राक्संयुतिकारकं देव्यवाच स्वल्पैरोपि निर्मिते सम्राजं प्रस्देवानतर्पणस्कृतं तत्सर्वैषुधीमतस्य भूय सम्प्राप्तधेनुदेवाद्वत्सतः सावर्णिको नाम मनुर्वान् भविष्यते वैशवृतया यश्च परस्मदैवाञ्जितं रचं संसितव्यान् भविष्यते मार्गनिवजित्वा दयोर्देवीतापरिषदं परं विभवान्तर्दोषद्य भक्त्या दिव्यावरं लब्धस्तु समासवनिभूता मनुष्यं दिव्यावरं लब्धस्तु सूर्याजन समासत सवरित मनो क्लीं ओम सरस्वती मार्गणे प्रणसुब्रह्मणि गुणदेवात्म सूर्यत्वक्षीरप्रदानं नाम देवदोष श्री दुर्गार्पणमस्तु। ओम नमः चंडिकाय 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 नमः चंडिकाय। ओम प्रथम चरित्रस्य ब्रह्मर्षि महाकाल देवता गद चंदनंद शक्ति का बीजं कृतं विविध स्वरूप महाकाल प्रतिप्रचरितवेगिनियोगः ध्यानं खड्गं जाग्रगदेषु जापरिगान् शूलं भुषुण्डिं शिरा शङ्खां चन्ददतिं करैस्त्रिनयनां सर्वाङ्गभूषावृतां दशकां सेवे महाकालकां यामास्तौत्सपते हरो कमलजो हन्तुं मधुं कैटवम्। ओम ऐं मार्कण्डे वज्रमणि सूर्यतनयो मनुगते निशामदपतिमिस्रात् गतो महामनुभाविनिधामनुमन्द्राद्वसवमहाभागसामृतनियोरवे स्वारोचिषेन्द्रे पूर्वञ्चैत्रवंशबुध्वस्तुतो नाम राजवसमस्तचितमण्डलितसपालयत सम्यक् प्रजास्तपुत्राणि भवरसान् भविष्यद्रव भूभागोलाविदस्रदस्रैरभादिविदर्मदिवृलदण्डेनामनुरविसदयुधे तथा सुपरमाया तुनिजाति भवद् ग्रन्थसमाभङ्गितस्ताप्रबलार्वे कोशबलं चावृतं तत्रापि सवृत ततो स्वामसभूपदेकागहमविषगामगहनं मनम् स्वजनेन च संदिग्धतेषु अधिस्थापिते पंचनाम यदापित दुःखित दोष विशेषमतक स्वर्गदेव महाकोश जन्मकिरण सा विद्या वर्मा हरि नेत्र कदाल तुम स्वाहा तुम सुधा तुम इष्टकार सुधा तुम सुधा तुम श्री नित्य राम देवी तुम सर्वदा संक्षिप्तं तेलोकप्राणय सनदखिलसन्न्यासमूर्तस्तुदुरायुधाः आकिमिदति क्रोधदापशमैजास्त्रमैजादावतां शब्दमशिजुर्विदासतसुदेव्याप्तलोकत्रयं तुषा। बलम सुविदाश पातालम देवन जान सुरतम दिशो विशेषरण समन्तात् विशेषताम तत प्रवृत युद्धम दया देव सुरत विषाम सदादेव उदा रूपते रपति कुंदन दोष सेना इजु राघवासुरा युधे चामर शायने चतुरंग बलम तवरतनम षड्विरुता करो मासुरा वजदानम सहस्रण महानो पंचाशद विशेषण तेर सेन मासुरा विदानम सदै चार विरसकलो युधेरण विज वज गोरेण परिभारत विदाम कुंडे मध्ये तस्मन दास विरालोकदान षड्विरुता युधैः न युधे संगीत दानाम परिवर्तने च यत्र जोरतनगर युधे संगीत दिवस तत्र महासुरा कोटि कोटि युधो संयोगे देवा खड्गे परशुमणि शक्ति शक्ति सा विधिवदान चंडिका देवी देव सत्य समुद्र गुण गण शत सहस्र शुभ मेंदी बालाजी पट ना शत सुरगणम देव शक्ति वरण दापद यंत पठान गण शंकर दा भरे बदंगा जात देवान्य देवस्मि यद महोत्सव देव देव विश्व देव संग विश्व नगर नगर विशेष सुन जगन मातृ मध्य मध्य वरण खंड संग होता आसुरन वै वासन मध्य जान घर जद जिदाति गता श्री गण पद पर मत अनुवाद गदे अभु शेर दे वे मुझ ओम भिन्ना शुल्ल मध्य नंतर शरो गेन गेदा के चरणाजरे क्षणो करण प्राणाम उच्चतर जार्दना के जन पाद जिन्न जिन्न ग्रीवस्ता परिजन वेदुर निशा मने विदा विदारिदाः विचन जंगास्ता परेश वेदुर व्याम सुरा के बाबूजी चरणा के जिति विदा गदा जिन विचान्य शिर सिपदा मनरुदा गंधा योधुर देव वेद मनोदा जिन जापरे दुर देव दुर आश्रिदाः कवंदा जन सिर सकट के शक्ति शिवाने दश भाषण देव मन्य महासुरा ते नगांग सुर सुर शिव सुंदर आगम सवत तत्र समरण शोणितो गाश महान दश दश पुरुष रूपं देशासुर जन्य सर्वर्ण सुर भाजनम जन्य सामासुरम सुरणम ताम्बिका जन्य निन्य जय वन जड़दार महाजस कुमार मोदर श्री जंत केसर श्री अभिमरण मुरु श्री मरारीणाम सुने जन्मति देव्यागणजित श्री मुजो देवी ओम स्वस्ति मार्गे निपुण सामने के मंदिर देवी मार्ग महिषासुर सेन मुजो नाम द्वितीयोत्सव श्री दुर्गार्पणमस्तु। ओम ध्यानम ओम भानुसहस्रकान्ति वरुणक्षोभां शिरोमालिकां रक्तालितभयोधरां चपटीं विदां वीतिवरं हस्ताब्जं ग्रान्तिर्विलसाद्भद्रार्विन्दस्यं देवन्दयमांसु रत्नमुडां वन्देर्वन्दस्यस्तां शिरवाजदेनमानन्दजन्मलोकमासुरदेनाशिगोपदेवताम्बिकां स देवीं सर्ववर्षणवर्षमृतस्वरत्नामेरुकृष्णसिंहं सर्वद्गणां जगानदुर्गान् वाणिरन्तारं विभाजनं चतुर्सद्योध्वजं सात्समुचितं वेव्यादजैविकात्र चुन्नधनमानमाशुगैः सचनधनमयदो सदोष्व सत सारदे पदावतां देव चरण रोज रात कुमार कटकन दृष्टान मदने वचकान विजय सवि देवी मति भगवान तस्या कटक वजम राबाल नर्मदंदा स्पर्शकर सूरम जगवादन लोचन शिव तत्व वल्दे कलम आसुरा चजुल मानत जोभि रावे बे ममाम बलाद श्रद्धावद जुलम देवी सुलम मुंज तज जुलम जता देन तम मासुरा तस्मिन् महावीर मय जमपतो जगम वजुर गजा रूढा जामन दृदानना सोपि शक्ति मोजाद देव तम विकादम करव्यतम उपाध्याम से ब्रह्म विष्णु शक्ति निबद्धम त्रिजाग्र समन्वयदा जय जामरा शुलम पाण दभित जिन जगत देवी कृतगदा पाद जूनियामास ज्योतमस्करम निपरण दामरोदान्दगम उग्रासमग्रवीरं जतदेवजामारुं दिरतजूलमिजगान भूमिजुराजगत्यात्पादयामास वज्रा दुर्धरं दुर्मगम जोपसरणिमक्षं देवसशीमन्तुसनिमयि साधुरसविश्वस्वरूपेन्द्रजमदानगण कुरजवेदा प्राण धर्मदणा जन जगपदार्थं प्राण ब्रह्मणे शोधर भवनि गणपदयामास भूतले निभात्य प्लवदानिकं वेदावद्रोजराजयं सोऽपि गोपान् महा वीर गुरुजन महिला विंगम प्रदान पिजन शिव गुरुनि जुना महि शिव लांगुल तजावति बुलामे सर्वदा विंग धूत सिंह विन नाच गण विन गणा शासन शिव देवी दुनमसला निर्दि गुण समाद पाद पदंत महासुरम दिवास निगा गोपद दात दाकृत जीव तात सवै भाषण दुवत महासुरम कुलाक्षरं देव्युवाच गजगजनं मूढा मदयावद्यामि मया द्वै देवता ऋषिरुवाच एवं वेदेनाक्रम्य कण्ठे शूलेन नमताडयत् तदसोऽपि मदाक्रान्ततया तदा धनिष्कान्ते वासि देव्या वीरण समृता धनिष्कान्ते वासि मानवासुरः तया महासिना देव्या शिरचित्वा निपाततो आकृतं सर्वं तत् सर्वं नाशत प्रार्थना जगत् सकला देवतागणः तुष्टुस्तां सुरा देवीं सा देवीर्महर्षिभिः जगद्गन्धर्वदेवनाथ जापसरोगण ओम सरस्वती मार्गेण पुराण श्रावणिक मन्दिरे देवी माते महिषासुरमोक्षणां तृतीयोऽसु श्रीदुर्गार्पणमस्तु। ॐ ध्यानम् ॐ कालाभ्राभां कटाक्षैरकुलपदामौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपालं त्रिशुकविक्रयरुद्भान्तिं त्रिनेत्रां स्कन्दादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाज्ञां तीर्थसपरिवृतां सेवितां सेन्द्रिकां हेमऋषिर्वाच शक्रादया सुरगणा निदयति वीर्य तस्मिन् दुरात्मने सुरारिबलजलभ्य तां तुष्टुभो प्रणतिनमलश्रोधरांसा वाग्भिः प्रहर्षबलगोत्कमचारुदेह देव्याय तदमिदं जगदात्मशक्त्या विश्वेशदेव गणशक्ति समूहमूर्त्या तामम्बिकामकलदेव महर्षिपूज्यां भक्त्या नतास्मृता दुष्मानि सहनः यस्या प्रभामतलं भगवानन्द ब्रह्म हरचनः भक्तोमलं बलं च सा चण्डिका कलजगत्परिपालना या श्री स्वयं सुहृदना भवनेश्वलक्ष्मीः पापात्मनां हृदयमदीयश बुन्देः श्रद्धा सदां कुलजनप्रभस्य लज्जा तां तां तास्म परिपालते विश्वं किं विरणयामदमरूपचिन्तमेदं किं चादिवीर्यमसुरक्षाय कार्यभूरे किं चावेषु तवाद्भुतानि सर्वेषु देवेषु देवगणाधिकेषु हेतु समजगतां त्रिगुणाभिदोषैर्ज्ञास्य हरिहरदाभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत भव्याकृता हि परमा प्रकृतिस्थमान्यः यस्या समस्तसुरता समुदीरणेन तृप्तिं भयाति सकलेषु मगेषु देवे स्वाहा शिवै प्रतिगणस्य तृप्तिहेतु चक्षारसेतुमतयेव जनीस्वदा च या मुक्तिहेतुर्वचिन्त्यमहान्तता अभ्यसतेषु नितेन्द्रसप्तसारीः मोक्षादिभिर्पुनर्भिरस्तसमस्तदोषैर्विद्यासिता भगवती परमा हि देवी शब्दात्मिका सुमलर्जिषां निधान मुद्गीधरम्यपदपाठवतां नाम्नां देवी त्रये भगवती भावभावनाय वातः सर्वजगतां परमार्तिहन्द्रे मेधासि देवी विदाकुलशास्त्रसारा दुर्गा दुर्ग भवसगरणौरसंगा श्रीकैटभरै हृदयकृताधिवासा गौरी तुमेव शशि मौलिकृतप्रतिष्ठा ईषत्सहस्रमौलिपरिपूर्णचन्द्र बिम्बानुकारिकनुगतं कान्तिकान्तम् अत्यद्भुतं परितमातृषा तदापि भद्रं विलोक्य वशसा महिषासुरेण दृष्टदेवगुपितं भ्रुकुटिकटाल मुद्दच्छांसदृशच्छमयन्न सद्यः प्राणमोचविशेषसदैव छत्रं कैर्यविदयगुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशति गोपतिकुलानि विज्ञातमेतदधुनैव इदस्तमेतन् इदं बलं सुबलं महिषासुरस्य तेषां मदा चर्पदेषु धनानि तेषां च सीतधर्मवर्गः धन्यास्तैव नमृतात्मजप्रत्यधारा येषां सदा विदधा भवति प्रसन्ना धर्माणि ते सकलानि तदैव कर्म यत्तादृता प्रतिदिनं सकलीकरोति स्वर्गं प्रयाति चतो भवति प्रसादात् लोकत्रये फलदानुदेवि तेन दुर्गे स्मदा हर्षि भीतिमेषन्तो स्वस्ति स्मृता मतिमतिं शुभां ददासि दार्थ दुःखभयहरणकधन्या सर्वोपकारकरणा सदार्थचित्ता एभिर्हृदय जगदुपैति सुखं ददेते कुर्वन्तु नाम नरकाचिराय पापं संग्राम मृत्युमधिकं देवं प्रियान्त। मया ख्यातं तावत् कथयामि ते ह्रीं चक्रम जय ददतिं गणान्तविलसत् श्रीशांशुदुर्यप्रभां व्रीदेहसमुद्भवां त्रिजगता माधार पूर्वामन्त्रसरस्वती मनुभजे शुम्भादिते ओं क्लीं ऋषिर्वाचपुराशुं निशुम्भाव्यां सुराभ्यं श्रीपदे त्रिलोक्यं एकभागचता मधुबलाश्रयात् ताभ्यं सुहृदां तत्त्वधिकानुदे नमो चक्राचे वरुणस्य च ताभ्यवनोर्धिं च वहं च कृतर्वहनि कर्म च चतुर्देवनिर्धूता प्रश्राज्या पराजिताधिकारदाभ्यां सर्विनाकृता महासुराभ्यां तां देवी संस्मरते पराजितां तस्यास्माकमरो दत्तो यथा पदस्मृताखिलाः भवतां नाशयिष्यामि तदजनत् परमापदे कृत्वा मदें देवा हिमन्तं नगेश्वरं जगमोस्तत्र देवीं विष्णुमयं चतुष्टुः देवा ऊचुः नमो देवे महादेवे शिवाय शतं नमः नमः वृद्धाय नित्य प्रदास्मदां ज्योताय नमो नित्याय गौरी नमो नमः योजना चन्द्ररूपिणे सुखाय नमः कल्याण कुर्मो नमो निर्देव वरदां लक्ष्मी शर्वाणी ते नमो नमः दुर्गा दुर्गा सार सर्वकारणे ख्यात देव कृष्णाय नमो नमः दिशुमय रुद्राय तथा नमो नमः नमो जगद्विद्याय देवी कृते नमो नमः या देवी सर्वभूतेषु विष्णुमय सर्वदा नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु त्रिविधे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लज्जारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु शान्तिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु कान्तिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टिरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः या देवी सर्वभूतेषु भ्रातृरूपिणे नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः इन्द्रियाणां सकलेषु भूतेषु ततं तस्यै देवी नमो नमः चित्रपणियाकृसमेत व्याप्ता जगत् नमः तस्यै नमः तस्यै नमः जय नमो नमः सुदासुरे परमेश्वरेन्द्र सेविता करोतु सानुशुभेतुरेश्वरे शुभानि भद्राणि गन्ध जावदयासमज्योतिपीतैरस्माभिरेषा यासुरे नमस्ते आचरमदाचरणमि विन्द्यन सर्वाबुद्धपतिविनामनमूर्तिविशेषशीलवाजिमातायुगदानदिवानदरभारतनाथवैश्वये जानव्यनमृतनन्दसर्वदांसुरांसुरोद्वैश्वैतैर्काशैर्भूतादाशसमयभूताशिवासुतरमैतद्रियते शोम्पदैत्यनिराकृतैः देवै समेतैः समरिणुमेरराजितैश्वरकुलदास्यावरोधाम्बिका कौशिकेतिमस्तेषु लोकेषु गीतेस्यामृतां कृष्णावत्साभिपार्वतीकलिकितमाज्ञातमाचलकदाशतम्बिकां परपुरुषपुराणसुमनोहरं तदचण्डमुण्डचक्रतौ शुम्रशम्भयोगाभ्यां सुभाषाज्ञातवती सुमनोरगभ्यासमार्चवासन्ति मातृदेवी सामुद्रे क्वचित् रूपं कृष्णं चेन चिदोदम ज्ञातां काव्यं देवी क्रियतां शास्त्रेश्वरस्त्रीरत्नमतिचारभागी दोतन्ति शास्त्रेश्वरतां भुवं कृष्णमरति यान्यदानि मुनिव्याश्वादिनि वै प्रवोदलोक्यतमस्तानि तामृतं भाति देग्रहरमतसमानि दोजरतं पुरन्दन भजासोशामसि वज्रैश्रवाय विमानमंसेतुमितृणमालपङ्कजं दूतवाच देवदेश्वर शुम्भद्रैलोक्य परमेश्वर दूतु अप्रसिद्धस्तेन सर्वासु सदा देव्योनिषदाकल्पैताय सदा शृणुष्व तदा मम देवमशानुगयज्ञभागानहं सर्वान् भजनमृतैलोक्य वर्धनानि मम शानशदा गतैव चरित्वामदेव निर्वाणं चिरुतमद्रोद्भूतमश्रुतं ममामरेः उच्चैस्वसङ्गं तत्प्राणिपद्यासमर्पितं यानि जान्यानि देवेषु गन्धर्वेषु भूतानि भूतानि तानि मयि। मह्येव शोभने रत्नभूतां देवी लोके मन्यामहे वयं श्रातमस्मानुभागजगदोमनुजं वाविष्णुविक्रम भजतं जलाभाङ्गिरत्नभूतासि वै यदा परमैश्वर्यमातुलं प्राप्स्यते मद्वरिकृतबुद्धसमालोचमद्वरिकृतं भज श्रीशिर्वाजति सदा देवी गम्भीरस्मिता जगो दुर्गा भगवती भद्रायुधं धारयते जगदेवी वाजते मुग्धं दया ज्ञातृ मध्या। हे चंड हे मुंड बलेल भवि परिवार दो तद गज तद गत्वा च सासमनियतां लघु केशव कृतपद्वाय दीव चंद्रे उदय दे राशि जय सर्वैर सुरे मिनितां समतां दुष्टां संगे समिपात सिंह भगवतां बुद्धानि तामदामिका ओम सुश्री मार्गणे प्रणसामणि गुण देवा शुंभ शुंभ सैन धुलोचन मोचो नाम शश्वतुर्ति दुर्गार्पणमस्तु ध्यानम्। ओम ध्यायेयमृतपीठशुक्लप्रदां जानवतं श्यामलाङ्गं सर्वजयशकलधरां दलकिमाद्यन्ति वक्कलारपदमालश्रियामितविलसज्ज्वलिकां रथवस्त्रां मातङ्गशक्तमन्त्रामधुमधुमदां चतुर्भुवतवासिबलं ऋषिरुवाच आज्ञां दासदुदाजनपुनपुरोगमागिसुरकमलपिदायुर्पितदायिलाः तद्रिष्वस्ततो देवीशन्दासमस्तां सिंहसुपरिशरणसिंहमधिकाचरसुरदां शक्ति साप्ययौ तत्र वाराहे भगवान प्रहार विद्वता वैष्णवी समरे जैन किरण जगान हददा ध्यान चंद्रतम सुरेश वैष्णव चक्र भिन्न सुरेश रस रस वैष्णव जगत व्यातम महासुरे शैता जगान कुमारी शूलादि वीर भवे। राश्रयामि ओम राजवाच विचित्रमिदमाख्यातं भगवन् भवतां देवचरितमात्मरतिविजदासं भूय चेजामं श्रोतुमृतिविजनिपात चकार शुम्भ यत्कर्मणि शुम्भ जाते गोपनिशील वाच्यकार गोपदलमृतिविजनिपाते शुम्भाद्रुण शुम्भश्च हतेष्वनेषु जावयानि मनसु महाद्रुण देवलोकमशुभतमं धामनि शुम्भतमुखे सुरसेनया तस्य कृतदा हरेशे पाशवेषु मातुराचन्द्रशुपुटा क्रुद्धाव धन्तं वायु गजं महावीर शुम्भ परिमितान्यन्तमिकां कृत्वोपात् इष्टातं तु महाद्रविशतुयुधपति वासी देव देवन् शुम्भ सर्वशमति वग्रमिके परिषदो शिशादाभ्यां ताड्याम चंगेश्वरगिरसुरेश्वरनिशुम्भुनितम खड्गं चारुजावदा सुब्रह्म चर्दान मुरलिसिंहं देव्यवानमोतमते माने देवी सुरनाथ मोतमते छिन्न खडे शक्तिं शिक्षे ससुरमामसि मावदा गोपाद मातु निशुम्भ कुशलं जगन्नाथ धन्वाजयतं देवी जाप जुड्यदा विद्यादं सोपदं सिंहमानाद देव महामदे पुर्यामदे गणं काम देवी देशो दश।